श्रीगरुडोवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरं यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चयननैर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतो वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रीकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुष्पं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागं प्रशमनं विश्वभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यमं महासुरं जघान शरणं तत्स्यास्त सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं इन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यामाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम् पञ्चास्यं च्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैः रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कतेशं महोत्राहं सर्वशत्रुहरं परं शत्रुसंहारमारक्ष श्रीमन्नपद्मुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुच्यति मुच्यति वामलता इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्तिकरं शुभं चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करं
षट्वारं च पठेन्नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन्नित्यम् अष्टकामार्थसिद्धिदम् नववारं पठेन्नित्यं राजभोगं वाप्नुयात् दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् सर्वसिद्धिर्भवेत् ध्रुवम् सर्वसिद्धिर्भवेत् ध्रुवम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरं यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चयननैर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतो वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं द्विकोटिकोटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुष्पं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागं प्रशमनं विश्वभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यमं महासुरं जघान शरणं तत्स्यास्त सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं हिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यामाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम् पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैः रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कतेशं महोत्राहं सर्वशत्रुहरं परं शत्रुसंहारमारक्ष श्रीमन्नपदमुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुच्यति मुच्यति वामलता
इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन् नित्यं सर्वसम्पत्तिकरं शुभं चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षट्वारं च पठेन् नित्यं सर्वदेववशङ्करं सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् अष्टकामार्थसिद्धिदं नववारं पठेन् नित्यं राजभोगं वाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् सर्वसिद्धिर्भवेत् ध्रुवम् सर्वसिद्धिर्भवेत् ध्रुवम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरं यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चयननैर्युतं बाहुर्भिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वतो वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं कोटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुष्पं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागं प्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यमं महासुरं जघान शरणं तत्स्यास्त सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खड्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं इन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहं प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यामाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम् पञ्चास्यं च्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैः
रूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्राहं सर्वशत्रुहरं परं शत्रुसंहारमारक्ष श्रीमन्नपद्मुद्धर। ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुच्यति मुच्यति वामलता। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं च पठेन् नित्यं सर्वसम्पत्तिकरं शुभं। चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं। पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करं। षट्वारं च पठेन् नित्यं सर्वदेववशङ्करं। सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठेन् नित्यम् अष्टकामार्थसिद्धिदम्। नववारं पठेन् नित्यं राजभोगं वाप्नुयात्। दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवं। सर्वसिद्धिर्भवेत् ध्रुवं। सर्वसिद्धिर्भवेत् ध्रुवम्।